अयि उत्सवप्रियाः श्रोतारः, संस्कृतसाप्ताहिक्याः होली विशेषाङ्केऽस्मिन् भवतां समीषां हार्दिकं स्वागतम् अभिनन्दनं च। भवतां सहृदयानां मनोविनोदकरम् अङ्कम् आदाय पुनरेकदा उपस्थितोऽस्मि अहं दिव्यानन्द झाः। अयि श्रोताः श्रोतारः, कार्यक्रमस्य शुभारम्भः सुभाषितरत्नेन क्रियते, तच्च प्रस्तौति मम सहयोगिनी ऋचा झा। श्रूयतां भवद्भिः। एकवर्णं यथा दुग्धं भिन्नवर्णासु धेनुषु, तथैव धर्मवैचित्र्यं तत्त्वमेकं परं स्मृतम्। अर्थात जिस प्रकार अनेक रंगों की गायें एक ही रंग का दूध देती हैं, उसी प्रकार विभिन्न प्रतीत होने वाले धर्मों में भी वास्तव में एक ही परम तत्व का उपदेश दिया गया है। मित्राणि, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति। प्रभागेऽस्मिन् होली पर्वणः अवसरे युवराजकविरचितं मनोरञ्जकं होलीकाव्यं प्रस्तौति सुमधुरेण स्वरेण अस्मदीया सहयोगिनी रिङ्कू जोशी। रमन्तां समीराङ्गरङ्गेण साकं सुचित्ते भवेदार्द्रभावोऽपि नित्यम्। मिथो भावयत् भव्यरूपेण होल्यां वृषं सख्यरङ्गेण लोकाः रमन्ताम्। इयं होलिका रङ्गपर्व प्रसिद्धा, सुसख्येन चाहं त्वया रञ्जनीयः। सुचित्तं मदीयं त्वदीयं नितान्तं, सदा हार्दभावैः प्रपूर्णं भवेत्तत्। निवृत्तिर्भवेच्छत्रुतायाश्च लोके, प्रवृत्तिर्भवेन् मित्रतायां च लोके। महादुःखभारेण मुक्ताः जनाः स्युः, इयं होलिका श्रेयसे स्यात् समेभ्यः। अहो स्वादुखाद्यं निधायात्र दिव्यं, गुजीयेति मिष्टान्न मादाय पात्रे। वहन्तीं प्रियां चापरे मिष्टपेयं, स्मरन्नेव होल्यां जगद्हर्षमेति। साधु साधु। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकी वार्ताः आदाय उपस्थितास्ति मुदिता वेतालः। इस्राएल देशे भारतस्य UPI कार्यं करिष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू वर्येण सह उपवेशने सन्धिपत्रं हस्ताक्षरितम्। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवोचत् यत् सोशल मीडिया इत्यत्र कृत्रिम सामग्रेः निर्माणं तदीय सहमतिं विना नैव कर्तव्यम्, यस्य मुखं ध्वनिः उत वा व्यक्तित्वं सामग्रेः निर्माणे क्रियते। एतत् वक्तव्यम् अमुना नवदिल्ल्याम् एकस्मिन् सम्मेलने प्रदत्तम्। ऋतुविज्ञान विभागेन ऐषमः मार्च मासे देशस्य नैकेषु भागेषु असामान्य घर्मस्य अनुमानं प्रकटितम्। उत्तर पश्चिम राज्येषु तापमानाधिक्येन खाद्यान्नमपि प्रभावितं भविष्यति। 20-20 विश्व चषक क्रिकेट स्पर्धा मालिकायां सुपर 8 इति वर्गे भारतेन जिम्बाब्वे दलं 72 धावनाङ्कैः पराजितम्। धन्यवादः। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते धर्मोपदेशकाः शाब्दिकप्रवराः श्रीमन्तः शिवदत्तमिश्रमहाभागाः। सम्प्रति अस्मदीय सहयोगिना कृष्णप्रसादोपाध्यायेन साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञानप्रवाहं प्रति मिश्रमहाभागानां विचारान्।
अयि भो सरसिकश्रोतारः संस्कृतसाप्ताहिक्याः अस्य अङ्कस्य ज्ञानविज्ञानाख्ये प्रवर्गे अहं कृष्णप्रसादोपाध्यायः एकं ज्ञानानुरञ्जकं साक्षात्कारमादाय समुपस्थितोऽस्मि। अद्य अस्माभिः सह विचारविनिमयाय समुपस्थिताः सन्ति श्रीमन्तः शिवदत्तमिश्रपादाः। सम्प्रति आभारतं धर्मोपदेशकत्वेन प्रथिताः सेवानिवृत्ताः वैयाकरणाः डॉक्टर मिश्रचरणाः मध्यप्रदेशस्य राजधान्यां प्रतिवसन्ति। अस्तु, आचार्यपादाय नमः। अत्र आकाशवाण्यां स्वागतमस्ति भवतः। समयदानाय च धन्यवादाः। साधुवादार्हः कृष्णप्रसादोपाध्यायः साप्ताहिके ज्ञानविज्ञानसत्रे सहर्षम् उपस्थितोऽस्मि। श्रीमन्, कृपया आत्मनः शिक्षा दीक्षादि विषये ब्रुवन् धर्मोपदेशकस्य प्रमाणपत्रं कुतः केन प्रकारेण च साम्प्रतिकाः छात्राः प्राप्तुं शक्नुवन्ति, कदा कथञ्च भवता प्राप्तं, तदपि कृपया श्रोतृभ्यः निर्दिशतु। मत्कृते यद् भवान् पृष्टवान् तत्तु ग्रामतः प्रारभ्य क्रमशः विलासपुरतः वाराणस्याम् आचारपर्यन्तं मदध्ययनं जातम्। वाराणस्यामेव धर्मोपदेशः इति उपाधिः लब्धवान्। सम्प्रति तादृशी व्यवस्था तत्र उतो वा अन्यत्र वर्तते धर्मोपदेशकानां कृते इति तु नैव जानाम्यहम्। महोदय, स्वकीये छात्रजीवने भवता कीदृश्यः समस्याः अनुभूताः, कीदृशाश्च संस्कृतछात्राय समस्याः तदा आसन् यदा भवान् शिक्षकीय दायित्वं निर्वहन्नासीत्? कृपया तुलनात्मकदृष्ट्या कीदृशानि च सौकर्याणि काठिन्यानि वा साम्प्रतिकछात्राणां पुरतः सन्ति इत्यपि निर्दिशतु। प्रायः संस्कृतछात्राणां कृते आश्रममठपक्षतः सार्वकारिकपक्षतः च व्यवस्था द्वे वर्तेते। आश्रममठेषु अध्ययनरताः छात्राः शिष्टाः सदाचारिणः विद्वांसश्च भवन्तीति नास्ति सन्देहः, किन्तु तत्र सुखसौविध्यपक्षे काठिन्यम् अपि अनुभवन्ति मन्येऽहम्। सार्वकारिकक्षेत्रे केन्द्रीय एवं राजकीया व्यवस्था अस्ति। केन्द्रीय संस्कृत व्यवस्था तथापि सुलभा एवं च सुकरास्ति, किन्तु उभयत्र अनुशासनस्य अभावः अनुभूयते। गुरुदेव, एकः संस्कृतशिक्षकः यो हि सार्वकारिकसेवातः निवृत्तो भवति, तदनन्तरं तस्य दैनन्दिनकार्यजातं कीदृशं भवेत् येन नैरन्तर्येण संस्कृतछात्राः लाभान्विताः भवेयुरिति मे अग्रिमः प्रश्नः। मन्येऽहं संस्कृतशिक्षकः सेवानिवृत्तः कदापि न भवति चेत् परिश्रमशीलः विषयसाधकः भवेत्। अध्येतॄन् छात्रान् तथा च सामाजिकरसिकान् स्वज्ञानेन सर्वदा सेवते। शोभनमेव भणितं भवता। आचार्यवर, भगवतः भागवतस्य प्रचारप्रसारेण सह संस्कृतजगते समाजाय संस्कृतछात्रेभ्यश्च स्वस्तिः स्यादिति धिया भवतापि किमपि आचर्यते उतो वा कर्तुकामोऽस्ति भवान् चेत् तादृशानां संस्कृतविदुषां मार्गदर्शनं करोतु कृपया। सम्प्रति यथा भवन्तः जानन्ति सेवानिवृत्तोऽहम्, तथापि अद्यापि बहवः छात्राः मम गृहम् आगत्य पठन्ति। अपि च गीता भागवत रामायणी कथाञ्च सत्सङ्गत्वेन कथयामि। ज्योतिषज्ञानेनापि बहवः जनाः अन्तेवासिनश्च लाभान्विताः भवन्ति। महोदय, भवता अत्युत्तमरीत्या उक्तं यद्धि अस्मद् श्रोतृभ्यः महल्लाभप्रदं भविष्यतीति मन्ये। परन्तु मम प्रत्येकं साक्षात्कारे संस्कृतभाषायाः विदुषां पुरतः एकः प्रश्नः सर्वदैव भवति यत् संस्कृतभाषायाः पुनरुत्थानम् अथवा तस्य सामाजिकस्वीकृतिः जनसामान्येषु सुलभतया कथं भवेत्। एतदर्थं च वयं संस्कृतरसलोलुपाः किं कर्तुं शक्नुमः। प्रश्नमिमं किञ्चित् परिवर्त्य अपि प्रष्टुमिच्छामि यत् समाजे संस्कृतस्य भूमिका का, किञ्च लोकाः संस्कृताय कुर्युरिति। कृपया मार्गदर्शनं कुर्वन्तु अस्मदृशानां संस्कृतसेवकानां। संस्कृतस्य पुनस्थापनाय
यद्भावना भवद्भिः प्रकटिता तत्तु सम्मानार्हः। विषयेऽस्मिन् मद्विचारम् इदमस्ति। कापि भाषा तदैव सुलभा सर्वग्राह्या च भवति यदा ज्ञान विज्ञान पूर्णा भवेत्। संस्कृत भाषा ईदृशी वर्तते, किन्तु पुरतः अद्यापि संस्कृत विद्वांसः छात्राश्च ज्ञानरताः विज्ञानविरताश्च दृश्यन्ते। यथा सर्वे गायन्ति संस्कृत देववाणी मधुरा सरला वैज्ञानिकी प्रचुर साहित्यमयी चास्ति नास्ति संदेहः, किन्तु विज्ञान पक्षं नैव प्रकटयन्ति। संस्कृत ग्रन्थेषु पदे पदे विज्ञानमस्ति। श्रीमद्भागवत पुराणे 2 स्कन्धे चरमः शद विशेषाणाम् अनेको संयुतः सदा परमाणु सविज्ञेयो नृणाम् ऐक्य भ्रमो यतः इति। परमाणु अणुर्दौ परमाणु स्यात् त्रश्रेणुः त्रयः स्मृतः जालार्करश्म्यवगतः खमेवानुपतन्वगात् इति। अणुः त्रश्रेणुश्च भाषते। अग्रे च भाषन्ति व्यासपादाः त्रश्रेणुं त्रिकं भुङ्क्ते यः कालः सा त्रुटिः स्मृतः। पुनश्च क्रमशः वेद लव निमिष क्षण पल दंड घटादि काल बोधम बोधयन्ति। अपि च आपो ज्योतिरसामृतम् इति अहर्निशम् अर्चना काले वैदिक मंत्रं गायन्ति विद्वांसः। तत्तु ज्ञानमस्ति, किन्तु जलात् विद्युतं प्राकट्य पाश्चात्याः विद्वांसः विज्ञानं स्थापयन्ति। अस्तु, यदा संस्कृत भाषा ज्ञानेन सह विज्ञान विहिता भविष्यति, विद्वांसाश्च गवेषणात्मकाः भविष्यन्ति, तदैव सामाजिकी सर्वग्राह्याश्च भविष्यतीति मन्येऽहम्। भवता संस्कृत श्रोतृवृन्दानां शोभनरीत्या मार्गदर्शनं कृतम्। अन्ते च प्रश्नमेकं पृष्ट्वा विरमामि। महोदय, संस्कृतछात्राणां शासकीयेतरक्षेत्रेषु किं भविष्यं, कथञ्च तस्य साधने छात्राः जागरूकाः भवेयुरिति। बहुशोभनं प्रश्नं पृष्टवान् भवान्। मन्येऽहं सम्प्रति संस्कृतछात्राणां भविष्यं समुज्ज्वलम् अस्ति। शासकीय क्षेत्रे तथा च सामाजिक क्षेत्रेपि विषय विशेषज्ञानां छात्राणां भविष्यं सौष्ठवमस्ति, नास्ति संदेहः। अस्तु, छात्राः परिश्रमशीलाः साधकाः सदाचारिणः तथा च समयानुसारेण सर्वोपाधिधारिणश्च भवेयुः। एतावत् समयदानाय भवते आकाशवाणीति पक्षतः आभार भाव भरित भावान् समर्प्य विरमामि। नमो नमः, धन्यवादाश्च भवते। समेषां कृते नमो नमः, आभारं च प्रकटयामि। जयतु संस्कृतं, जयतु भारतम्। आचार्याणां शिवदत्त मिश्र महाभागानां वचनानि श्रुत्वा जाताः वयं नितराम् आप्लाविताः। अयि संस्कृत प्रेमिणः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं सूचयति अस्मदीया सहयोगिनी निधि झा। केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनौ परिसरे भारतीय ज्ञान परम्परायाः विषये एकदिवसीयायाः कार्यशालायाः आयोजनं फरवरी मासस्य 27 दिनाङ्के समजायत। कार्यक्रमस्य माध्यमेन छात्राः, संशोधकाः, शिक्षकाः च भारतीय बौद्धिक परम्पराभिः सह सम्पर्कं स्थापयितुम् अवसरं प्राप्तवन्तः। फरवरी मासस्य 20 दिनाङ्कात् 22 दिनाङ्कं यावत् माउंट आबू नगरस्य सर्वेश्वर श्री रघुनाथजी मन्दिरे
81तमः पट्टोत्सवः अत्यन्तं श्रद्धया अनुशासनेन आध्यात्मिक मर्यादया च आयोजितः आसीत्। महोत्सवः पूज्य महंत डॉक्टर स्वामी श्री सियाराम दास जी महाराज नैयायिक वैष्णवाचार्यस्य निर्देशने समायोजितः। महोत्सवोऽयं न केवलं धार्मिक कार्यक्रमस्य अपितु ज्ञानस्य संस्कृतेः च एकीकृतोत्सवस्य अद्वितीयम् उदाहरणम् इति सिद्धम् अभवत्। अपराह्णे द्वितीये दिने रघुनाथ वेद विद्यालयस्य छात्राः न्याय व्याकरण विषयेषु शास्त्रार्थं च कृतवन्तः। अयि सहृदयाः श्रोतारः, जानन्त्येव भवन्तः यन्नातिचिरम् एव होली पर्व अशेष देशे सोल्लासम् आमानयिष्यते। तस्मात् अद्य बालमनोवल्लरी प्रभागे शृणुमः एतत् सम्बद्धाम् एव कथामेकाम्। ताञ्च रुचिकर शैल्या प्रस्तौति अस्मदीया सहयोगिनी साधना शर्मा। बालाः समीपे एव होलिकोत्सवः। जानन्ति वा होलिकोत्सवः किमर्थम् आचर्यते? तर्हि अद्य अहम् एकां कथां श्रावयामि। एकः दैत्यराजा आसीत्, हिरण्यकशिपु नाम्ना। सः इच्छति स्म यत् सर्वेऽपि जनाः तस्यैव पूजां कुर्वन्तु, किन्तु तस्य पुत्रः प्रह्लादः भगवतः विष्णोः महान् भक्तः आसीत्। अतः राजा क्रुद्धः जातः। सः स्वभगिनीं होलिकाम् आहूतवान्, यस्यै वरदानमासीत् यत् सः अग्निना न दहिष्यते। तर्हि सा प्रह्लादं स्वीकृत्य अग्नौ उपाविशत्। जानन्ति बालाः किम् अभवत्? भगवतः कृपया प्रह्लादः सुरक्षितः जातः। होलिका एव दग्धा। ततः भगवान् नृसिंहः प्रादुरभवत् एवं दुष्टानां नाशम् अकरोत्। एतस्मात् कारणात् एव वयं होलिकोत्सवम् आचरामः। बालाः, अस्याः कथायाः शिक्षा वर्तते यत् सत्यमेव जयते। होलिकोत्सवस्य शुभकामनाः बालाः। नमो नमः। साधु मनोहरा ज्ञानवर्धिनी च कथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगी पुरुषोत्तम शर्मा प्रस्तौति होली पर्व परकं संस्कृत हिंदी मराठी भाषा संगमम्। प्रथमं वाक्यमस्ति होलिकोत्सवः रंगानाम उत्सवः अस्ति। हिंदी में होली रंगों का प्रसिद्ध त्योहार है। मराठी में होली हा रंगाचा आनंदायी सण आहे। द्वितीयं वाक्यमस्ति अयम उत्सवः फाल्गुन पूर्णिमायां भवति। हिंदी में यह पर्व फाल्गुन मास की पूर्णिमा को मनाया जाता है। मराठी में हा सण फाल्गुन महिन्यातील पौर्णिमेला साजरा केला जातो। तृतीयं वाक्यमस्ति जनाः परस्परं वर्ण चूर्णं क्षिपन्ति। हिंदी में लोग एक दूसरे को गुलाल लगाकर शुभकामनाएं देते हैं। मराठी में लोग एकमेकांना रंग आणि गुलाल लावून शुभेच्छा देतात। चतुर्थं वाक्यमस्ति सर्वे मिलित्वा गीतानि गायन्ति नृत्यन्ति च। हिंदी में बड़े और बच्चे सभी मिलकर गीत गाते हैं और नृत्य करते हैं। मराठी में लहान मुले आणि मोठे सगळे मिलून गाणी गातात व नाचतात। पंचमं वाक्यमस्ति होलिकोत्सवः प्रेम्णः सौहार्दस्य च संदेशं यच्छति। हिंदी में होली प्रेम, भाईचारे और एकता का संदेश देता है। मराठी में होली हा सण प्रेम, ऐक्य आणि बंधुभावाचा संदेश देतो। धन्यवादः। प्रियाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्ना। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।